ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किम कुरुतसञ्जय। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किम कुरुतसञ्जय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आजातेन संरम्य राजा वचनामृतं पाण्डुपुत्राणाम् आचार्यमहतीं तनुं व्यूढां दुर्बलपुत्रेण तपसपितेन धीमता अत्र चूडामणि स्वासा भीमाभिरतमाली युधानो विराटश्च दुर्बलश्च महारथः दुष्टकेतुश्चैतानः पुरजित्कुन्ति भोजश्च शैलश्च नरसिंहः विरामन्युश्च विश्रान्तः प्रमोदश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये प्राणिबोधाविदोत्तमा नायका मम सैन्यस्य कन्यार्थं तान् प्रवीणिते भवामीश्वरस्य कर्णश्च कृतश्च सविजञ्जयः अश्वत्थामा विकर्णस्य सौमदत्तिस्तदैव च अन्ये च बहवः शूराः मदकेतजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धशालाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं निजमेतेषां बलं भीमाभिरक्षितं अयनेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। संजय उवाच तस्य संजयेन नष्टं सुहृदपितामहः सिंहनादं विनद्योक्षैः जगन्मौ प्रतापवान् ततः वेगश्च भगवानकवो मुखाः सहसैवाभ्यहन्यन्त सततस्तुलो भवत् ततश्चेतैर्हरैर्युक्ते महतिस्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा पुत्रो युधिष्ठिरः नकुलश्च देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः महारथः दुष्टद्युम्नो विराटश्च द्रुपदो द्रौपदेयाश्च सर्वसत्पृथिवीपते सौभद्रश्च महाबाहुः सघोषोदात्तराष्ट्राणां हृदयानि व्यधारयन् नभश्च पृथिवीं चैव कुमुदोऽप्यनुदातयन् अथर्वस्तां दृष्ट्वा धार्तराष्ट्रान्तविध्वजः नरभृतेजस्रसम्पाते नृत्यं पाण्डवः श्रीकेशं तदा वाक्यं युगमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये निरीक्षेऽहं योधुकामानवस्थितां कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानामवेक्षेऽहं जयेरमागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो विराकेशेन भारत सेनयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां रमणीक्षिताम् उवाच पश्यतां समेतान् कुरुनिति तत्रास्य स्थितां पार्थ पितॄन् आचार्यान् भ्रातॄन् पुत्रान् पौत्रान् सखीं सदा स्वसुरान् समुद्रश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विचिरीदन्नितमब्रवीत्। अर्जुन उवाच ईशेवं सुगतं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति एकदुष्य शरीरे मे रोमहर्षस्य जायते गाण्डीवं संसते हस्तात् वक्त्रैव परिदव्यते न च शक्नोमि वस्तातुं भ्रमतीव च मे मनः विनिक्तानि च पश्यामि विपरीतानि केशव न च श्रेयं पश्यामि हत्वा सजनमाहवे न काञ्चे विजयं कृष्ण न च राज्यं सुखा
कृष्णो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राजं भोगास्वानि च त इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुलाशाला समर्दिनस्तदा एतान्नहन्तुमिच्छामि गतोऽपि मधुसूदनः अपि त्रैलोक्यराज्यस्य हेतोः कृते विनियतदासानः का प्रीतिः स्यात् जनार्दन पापमेवास्ते तस्मान् हतत्वैतानाततारिणः तस्मान् नारावयं हन्तुं स्वजनं कथं हत्वा सुखिनः स्याम माधवः यद्यप्येतेन पश्यन्ति लोको परचेतसः कुलक्षयमिदं दोषं मित्रद्रोहे प्रपातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्य नश्यन्ति कुलधर्माः सनातनाः धर्मे नश्ये कुलं कृष्णम् अधर्मो विभवत्युतः अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलश्रियः स्त्रीषु दुष्टासु वाष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव दुर्लग्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेकेन च लग्नानां वर्णसङ्करकारकैः उस्यादन्ते जातिधर्माः कुलधर्माश्चराचराः सचलधर्माणां मनुष्याणां जनार्दन नरके धर्मासो भवति कर्तुं व्यवसिता वयं वैराग्यसुखलोभेन हन्तुं स्वजनमुद्रिताः विधिमाहतीकारं अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे देवतरं भवेत् एवमुक्तार्जुनः सङ्गे रथोपस्थौ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः एवमुक्तार्जुनः सङ्गे रथोपस्थौ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम